अथ श्रीकालीस्तोत्रम्। भैरव उवाच। शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरवपूजिता कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्मप्रकाशिनी कस्तूरी रसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा क्रीम्रोपा कुलगम्या च कमला कृष्णपूजिता कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेवकलाकल्पा लता कामाङ्गवर्धिनी कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी कुमारी पूजनरता कुमारी गणशोभिता कुमारी रञ्जनरता कुमारी व्रतधारिणी कङ्काली कमनीया च कामशास्त्रविशारदा कपालखट्वाङ्गधरा कालभैरवरूपिणी कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कङ्किनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा इति ते कथितं देवी गुह्याद्गुह्यतरं परं प्रपठेद्य इदं नित्यं काली नाम शताष्टकं त्रिषु लोकेषु देवेशे तस्या साध्यं न विद्यते। प्रातः काले च मध्याह्ने सायाह्ने च सदा निशे यः पठेत् परया भक्त्या काली नाम शताष्टकं कालिका तस्य गेहे च संस्थानं कुरुते सदा। शून्यागारे शमशाने वा प्रान्तरे जलमध्यतः वह्निमध्ये च सङ्ग्रामे तथा प्राणस्य संशये शताष्टकं जन्ममन्त्रे लभते क्षेममुत्तमं। कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकः सिद्धिमाप्नोति कालिकायाः प्रसादतः। भैरव उवाच। शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरवपूजिता कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्मप्रकाशिनी कस्तूरी रसनीला च काम्या कामस्वरूपिणी। ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा क्रीम्रोपा कुलगम्या च कमला कृष्णपूजिता कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेवकलाकल्पा लता कामाङ्गवर्धिनी कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी कुमारी पूजनरता कुमारी गणशोभिता कुमारी रञ्जनरता कुमारी व्रतधारिणी कङ्काली कमनीया च कामशास्त्रविशारदा कपालखट्वाङ्गधरा कालभैरवरूपिणी कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कङ्किनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा इति ते कथितं देवी गुह्याद्गुह्यतरं परं प्रपठेद्य इदं नित्यं काली नाम शताष्टकं त्रिषु लोकेषु देवेशे तस्या साध्यं न विद्यते। प्रातः काले च मध्याह्ने सायाह्ने च सदा निशे यः पठेत् परया भक्त्या काली नाम शताष्टकं कालिका तस्य गेहे च संस्थानं कुरुते सदा। शून्यागारे शमशाने वा प्रान्तरे जलमध्यतः वह्निमध्ये च संग्रामे तथा प्राणस्य संशये शताष्टकं जन्ममन्त्रे लभते क्षेममुत्तमं। कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकः सिद्धिमाप्नोति कालिकायाः प्रसादतः। भैरव उवाच शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरवपूजिता कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्मप्रकाशिनी कस्तूरी रसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा क्रीम्रोपा कुलगम्या च कमला कृष्णपूजिता। कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी। कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेवकलाकल्प लता कामाङ्गवर्धिनी। कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी। कुमारी पूजनरता कुमारी गणशोभिता कुमारी रञ्जनरता कुमारी व्रतधारिणी। कङ्काली कमनीया च कामशास्त्रविशारदा कपालखट्वाङ्गधरा कालभैरवरूपिणी। कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी। कामाकर्षणरूपा च कामपीठनिवासिनी कङ्किनी काकिनी क्रीडा कुत्सिता कलहप्रिया। कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया। कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा। इति ते कथितं देवी गुह्याद्गुह्यतरं परं प्रपठेद्य इदं नित्यं काली नाम शताष्टकं। त्रिषु लोकेषु देवेशे तस्या साध्यं न विद्यते। प्रातः काले च मध्याह्ने सायाह्ने च सदा निशे यः पठेत् परया भक्त्या काली नाम शताष्टकं। कालिका तस्य गेहे च संस्थानं कुरुते सदा। शून्यागारे शमशाने वा प्रान्तरे जलमध्यतः वह्निमध्ये च सङ्ग्रामे तथा प्राणस्य संशये। शताष्टकं जन्ममन्त्रे लभते क्षेममुत्तमं। कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकः सिद्धिमाप्नोति कालिकायाः प्रसादतः। भैरव उवाच। शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरवपूजिता। कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्मप्रकाशिनी। कस्तूरी रसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका। कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी। कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी। कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता। काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा क्रीम्रोपा कुलगम्या च कमला कृष्णपूजिता। कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी। कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेवकलाकल्प लता कामाङ्गवर्धिनी। कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी। कुमारी पूजनरता कुमारी गणशोभिता कुमारी रञ्जनरता कुमारी व्रतधारिणी। कङ्काली कमनीया च। कामशास्त्रविशारदा कपालखट्वाङ्गधरा कालभैरवरूपिणी कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कङ्किनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा इति ते कथितं देवी गुह्याद्गुह्यतरं परं प्रपठेद्य इदं नित्यं काली नाम शताष्टकं त्रिषु लोकेषु देवेशे तस्या साध्यं न विद्यते। प्रातः काले च मध्याह्ने सायाह्ने च सदा निशे यः पठेत् परया भक्त्या काली नाम शताष्टकं कालिका तस्य गेहे च संस्थानं कुरुते सदा। शून्यागारे शमशाने वा प्रान्तरे जलमध्यतः वह्निमध्ये च संग्रामे तथा प्राणस्य संशये शताष्टकं जन्ममन्त्रे लभते क्षेममुत्तमं। कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकः सिद्धिमाप्नोति कालिकायाः प्रसादतः। भैरव उवाच शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरवपूजिता कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्मप्रकाशिनी कस्तूरी रसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा क्रीम्रोपा कुलगम्या च कमला कृष्णपूजिता कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेवकलाकल्पा लता कामाङ्गवर्धिनी कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी कुमारी पूजनरता कुमारी गणशोभिता कुमारी रञ्जनरता कुमारी व्रतधारिणी कङ्काली कमनीया च कामशास्त्रविशारदा कपालखट्वाङ्गधरा कालभैरवरूपिणी कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कङ्किनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा। इति ते कथितं देवी गुह्याद्गुह्यतरं परं। प्रपठेद्य इदं नित्यं काली नाम शताष्टकं। त्रिषु लोकेषु देवेशे तस्यासाध्यं न विद्यते। प्रातः काले च मध्याह्ने सायाह्ने च सदा निशे। यः पठेत् परया भक्त्या काली नाम शताष्टकं। कालिका तस्य गेहे च संस्थानं कुरुते सदा। शून्यागारे शमशाने वा प्रान्तरे जलमध्यतः। वह्निमध्ये च सङ्ग्रामे तथा प्राणस्य संशये। शताष्टकं जन्ममन्त्रे लभते क्षेममुत्तमं। कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः। साधकः सिद्धिमाप्नोति कालिकायाः प्रसादतः। भैरव उवाच। शतनाम प्रवक्ष्यामि कालिकाया वरानने। यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी। कालरात्रिः कालिका च कालभैरवपूजिता। कुरुकुल्ला कामिनी च कमनीयस्वभाविनी। कुलीना कुलकर्त्री च कुलवर्त्मप्रकाशिनी। कस्तूरी रसनीला च काम्या कामस्वरूपिणी। ककारवर्णनिलया कामधेनुः करालिका। कुलकान्ता करालास्या कामार्ता च कलावती। कृशोदरी च कामाख्या कौमारी कुलपालिनी। कुलजा कुलकन्या च कुलहा कुलपूजिता। कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी। कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी। कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता। काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा। क्रीम्रोपा कुलगम्या च कमला कृष्णपूजिता। कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी। कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी। कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका। कामदेव कलाकल्प लता कामाङ्गवर्धिनी। कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका। कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी। कुमारी पूजनरता कुमारी गणशोभिता। कुमारी रञ्जनरता कुमारी व्रतधारिणी। कङ्काली कमनीया च कामशास्त्रविशारदा। कपालखट्वाङ्गधरा कालभैरवरूपिणी। कोटरी कोटराक्षी च काशी कैलासवासिनी। कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी। कामाकर्षणरूपा च कामपीठनिवासिनी। कङ्किनी काकिनी क्रीडा कुत्सिता कलहप्रिया। कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी। कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया। कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा। इति ते कथितं देवी गुह्याद्गुह्यतरं परं। प्रपठेद्य इदं नित्यं काली नाम शताष्टकं। त्रिषु लोकेषु देवेशे तस्यासाध्यं न विद्यते। प्रातः काले च मध्याह्ने सायाह्ने च सदा निशे। यः पठेत् परया भक्त्या काली नाम शताष्टकं। कालिका तस्य गेहे च संस्थानं कुरुते सदा। शून्यागारे शमशाने वा प्रान्तरे जलमध्यतः। वह्निमध्ये च सङ्ग्रामे तथा प्राणस्य संशये। शताष्टकं जन्ममन्त्रे लभते क्षेममुत्तमं। कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकसिद्धिमाप्नोति कालिकायाः प्रसादतः। भैरव उवाच। शतनाम प्रवक्ष्यामि कालिकाया वरानने यस्य प्रपठनाद्वाग्मी सर्वत्र विजयी भवेत्। ॐ काली कपालिनी कान्ता कामदा कामसुन्दरी कालरात्रिः कालिका च कालभैरवपूजिता कुरुकुल्ला कामिनी च कमनीयस्वभाविनी कुलीना कुलकर्त्री च कुलवर्त्मप्रकाशिनी कस्तूरी रसनीला च काम्या कामस्वरूपिणी ककारवर्णनिलया कामधेनुः करालिका कुलकान्ता करालास्या कामार्ता च कलावती कृशोदरी च कामाख्या कौमारी कुलपालिनी कुलजा कुलकन्या च कुलहा कुलपूजिता कामेश्वरी कामकान्ता कुञ्जरेश्वरगामिनी कामदात्री कामहर्त्री कृष्णा चैव कपर्दिनी कुमुदा कृष्णदेहा च कालिन्दी कुलपूजिता काश्यपी कृष्णमाता च कुलिशाङ्गी कला तथा क्रीम्रोपा कुलगम्या च कमला कृष्णपूजिता कृशाङ्गी किन्नरी कर्त्री कलकण्ठी च कार्तिकी कम्बुकण्ठी कौलिनी च कुमुदा कामजीविनी कुलस्त्री कीर्तिका कृत्या कीर्तिश्च कुलपालिका कामदेवकलाकल्प लता कामाङ्गवर्धिनी कुन्ता च कुमुदप्रीता कदम्बकुसुमोत्सुका कादम्बिनी कमलिनी कृष्णानन्दप्रदायिनी कुमारी पूजनरता कुमारी गणशोभिता कुमारी रञ्जनरता कुमारी व्रतधारिणी कङ्काली कमनीया च कामशास्त्रविशारदा कपालखट्वाङ्गधरा कालभैरवरूपिणी कोटरी कोटराक्षी च काशी कैलासवासिनी कात्यायनी कार्यकरी काव्यशास्त्रप्रमोदिनी कामाकर्षणरूपा च कामपीठनिवासिनी कङ्किनी काकिनी क्रीडा कुत्सिता कलहप्रिया कुण्डगोलोद्भवप्राणा कौशिकी कीर्तिवर्धिनी कुम्भस्तनी कटाक्षा च काव्या कोकनदप्रिया कान्तारवासिनी कान्तिः कठिना कृष्णवल्लभा इति ते कथितं देवी गुह्याद्गुह्यतरं परं प्रपठेद्य इदं नित्यं काली नाम शताष्टकं त्रिषु लोकेषु देवेशे तस्यासाध्यं न विद्यते। प्रातः काले च मध्याह्ने सायाह्ने च सदा निशे यः पठेत् परया भक्त्या काली नाम शताष्टकं कालिका तस्य गेहे च संस्थानं कुरुते सदा। शून्यागारे शमशाने वा प्रान्तरे जलमध्यतः वह्निमध्ये च संग्रामे तथा प्राणस्य संशये शताष्टकं जन्ममन्त्रे लभते क्षेममुत्तमं। कालीं संस्थाप्य विधिवत् स्तुत्वा नाम शताष्टकैः साधकसिद्धिमाप्नोति कालिकायाः प्रसादतः। श्रीकालीशतनामस्तोत्रम्। अथ श्रीकालीकवचम्। भैरव उवाच। कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच। शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं। न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी, विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातु पृष्ठतश्च कपालिनी, कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी, उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा, घनाग्रीवां सदा पातु बलाका बाहुयुग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो, मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा, ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी चकटीं पातु तथैव जानुयुग्मकम्, अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंही पत्रस्था देवतावतो, रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो। तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे, ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः। हिंस्त्रेभ्यः सर्वदा पातु साधकं च जलाधिकात्, दक्षिणा कालिका देवी व्यपकत्वे सदावतो। इदं कवचमज्ञात्वा यो जपेद्देवदक्षिणां, न पूजा फलमाप्नोति विघ्नस्तस्य पदे पदे। कवचेनावृतो नित्यं यत्र तत्रैव गच्छति, तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच। कालिकाया महाविद्या कथिता भुवि दुर्लभा, तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचं तु महादेवी कथयस्वानुकम्पया, यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच। शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं, न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी, विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातु पृष्ठतश्च कपालिनी, कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी, उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा, घनाग्रीवां सदा पातु बलाका बाहुयुग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो, मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा, ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी चकटीं पातु तथैव जानुयुग्मकम्, अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंही पत्रस्था देवतावतो, रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो। तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे, ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः। हिंस्त्रेभ्यः सर्वदा पातु साधकं च जलाधिकात्, दक्षिणा कालिका देवी व्यपकत्वे सदावतो। इदं कवचमज्ञात्वा यो जपेद्देवदक्षिणां, न पूजा फलमाप्नोति। विघ्नस्तस्य पदे पदे। कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच। कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच। शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातो पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातो कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातो विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातो कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातो बलाका बाहुयुग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातो स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातो नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी चकटीं पातो तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे। ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकं च जलाधिकात्। दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देवदक्षिणां न पूजा फलमाप्नोति विघ्नस्तस्य पदे पदे। कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच। कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच। शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातो पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातो कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातो विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातो कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातो बलाका बाहुयुग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातो स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातो नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी चकटीं पातो तथैव जानुयुग्मकम् अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंही पत्रस्था देवतावतो। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे। ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः। हिंस्त्रेभ्यः सर्वदा पातु साधकं च जलाधिकात्। दक्षिणा कालिका देवी व्यपकत्वे सदावतो। इदं कवचमज्ञात्वा यो जपेद्देवदक्षिणां न पूजा फलमाप्नोति विघ्नस्तस्य पदे पदे। कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच। कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचं तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच। शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातो पृष्ठतश्च कपालिनी। कुल्ला मे दक्षिणे पातो कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातो विप्रचित्ता तु चक्षुषी। उग्रा मे नासिकां पातो कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा। घनाग्रीवां सदा पातो बलाका बाहुयुग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो। मिता पातो स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातो नाभिं नारायणी तथा। ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी च कटिं पातो तथैव जानुयुग्मकम्। अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंही पत्रस्था देवतावतो। रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे। ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः। हिंस्त्रेभ्यः सर्वदा पातु साधकं च जलाधिकात्। दक्षिणा कालिका देवी व्यपकत्वे सदावतो। इदं कवचमज्ञात्वा यो जपेद्देवदक्षिणां न पूजा फलमाप्नोति विघ्नस्तस्य पदे पदे। कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच। कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचं तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच। शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातो पृष्ठतश्च कपालिनी। कुल्ला मे दक्षिणे पातो कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातो विप्रचित्ता तु चक्षुषी। उग्रा मे नासिकां पातो कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा। घनाग्रीवां सदा पातो। बलाका बाहुयुग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी चकटीं पातु तथैव जानुयुग्मकम्। अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे। ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकं च जलाधिकात्। दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देवदक्षिणां न पूजा फलमाप्नोति विघ्नस्तस्य पदे पदे। कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। भैरव उवाच। कालिकाया महाविद्या कथिता भुवि दुर्लभा तथापि हृदये शल्यम् अस्ति देवि कृपां कुरु। कवचन्तु महादेवी कथयस्वानुकम्पया यदि नो कथ्यते मातर्विमुञ्चामि तदा तनुम्। श्रीदेव्युवाच। शङ्कापि जायते वत्स तव स्नेहात् प्रकाशितं न वक्तव्यं न द्रष्टव्यम् अतिगुह्यतरं महत्। कालिका जगतां माता शोकदुःखविनाशिनी विशेषतः कलियुगे महापातकहारिणी। काली मे पुरतः पातु पृष्ठतश्च कपालिनी कुल्ला मे दक्षिणे पातु कुरुकुल्ला तथोत्तरे। विरोधिनी शिरः पातु विप्रचित्ता तु चक्षुषी उग्रा मे नासिकां पातु कर्णौ चोग्रप्रभामता। वदनं पातु मे दीप्ता नीला च चिबुकं सदा घनाग्रीवां सदा पातु बलाका बाहुयुग्मकं। मात्रा पातु करद्वन्द्वं वक्षो मुद्रा सदावतो मिता पातु स्तनद्वन्द्वं योनिमण्डलदेवता। ब्राह्मी मे जठरं पातु नाभिं नारायणी तथा ऊरो माहेश्वरी नित्यं चामुण्डा पातु लिङ्गकं। कौमारी चकटीं पातु तथैव जानुयुग्मकम्। अपराजिता च पादौ मे वाराही पातु चाङ्गुलीन्। सन्धिस्थानं नारसिंही पत्रस्था देवतावतो रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी कालिके घोरदक्षिणे। ऊर्ध्वमधस्तथा दीक्षो पातु देवी स्वयं वपुः हिंस्त्रेभ्यः सर्वदा पातु साधकं च जलाधिकात्। दक्षिणा कालिका देवी व्यपकत्वे सदावतो इदं कवचमज्ञात्वा यो जपेद्देवदक्षिणां न पूजा फलमाप्नोति विघ्नस्तस्य पदे पदे। कवचेनावृतो नित्यं यत्र तत्रैव गच्छति तत्र तत्राभयं तस्य न शोभं विद्यते क्वचित्। श्रीकालीकुलसर्वस्वी कालीकवचं श्रीकालिकार्पणमस्तु। ॐ देवी शैलपुत्र्यै नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। या देवी सर्वभूतेषु मा शैलपुत्री रूपेण संस्थिता। नमस्तस्यै नमस्तस्यै। नमस्तस्यै नमो नमः। वन्दे वाञ्छितलाभाय चन्द्रार्धकृतशेखरां वृषारूढां शूलधरां शैलपुत्रीं यशस्विनीं। पूर्णेन्दुनिभां गौरी मूलाधारस्थितां प्रथमदुर्गा त्रिनेत्रां पट्टाम्बरपरिधानां रत्नाकिरीटा नानालङ्कारभूषिता प्रफुल्लवन्दना पल्लवाधरां कान्तकपोलां तु गमकुचां कमनीयां लावण्यां स्त्रीमुखी क्षीणमध्यां नितम्बनीं। श्रीशैलपुत्री कवचम्। ओंकारः मे शिरः पातु मूलाधारनिवासिनी, ह्रींकारः पातु ललाटे बीजरूपा महेश्वरी, श्रींकार पातु वदने लावण्या महेश्वरी, हुंकार पातु हृदयं तारिणी शक्तिस्वघ्रता, फड्कार पातु सर्वांगे सर्वसिद्धिफलप्रदा। श्रीशैलपुत्री स्तोत्रम्। प्रथमदुर्गा त्वं हि भवसागरः तारणीं धन ऐश्वर्यदायिनी शैलपुत्री प्रणमाम्यहं। त्रिलोकजननी त्वं हि परमानन्दप्रदीयमान सौभाग्यरोग्यदायिनी शैलपुत्री प्रणमाम्यहं। चराचरेश्वरी त्वं हि महामोहविनाशिनीं मुक्तिभुक्तिदायिनीं शैलपुत्री प्रणमाम्यहं। श्रीशैलपुत्री स्तोत्रं श्रीशैलपुत्र्यार्पणमस्तु।